अथ त्रयोदशः सर्गः। रावणम् क्रुद्धमाज्ञाय महापार्श्वो महाबलः मुहूर्तमनुसञ्चिन्त्य प्राञ्जलिर्वाक्यमब्रवीत्। यः खल्वपि वनम् प्राप्य मृगव्यालनिषेवितम् न पिबेन्मधु सम्प्राप्य स नरो बालिशो भवेत्। ईश्वरस्येश्वरः कोऽस्ति तव शत्रुनिबर्हणा रमस्व सह वैदेह्या शत्रूनाक्रम्य मूर्धसु। बलात् कुक्कुटवृत्तेन प्रवर्तस्व महाबला आक्रम्याक्रम्य सीताम् वै ताम् भुङ्क्ष्व च रमस्व च। लब्धकामस्य ते पश्चादागमिष्यति किम् भयम् प्राप्तमप्राप्तकालम् वा सर्वम् प्रतिविधास्यसे। कुम्भकर्णः सहास्माभिरिन्द्रजिच्च महाबलः प्रतिषेधयितुम् शक्तौ स वज्रमपि वज्रिणम्। उपप्रदानम् सान्त्वम् वा भेदम् वा कुशलैः कृतम् समतिक्रम्य दण्डेन सिद्धिमर्थेषु रोचये। इह प्राप्तान् वयम् सर्वान् शत्रूंस्तव महाबला वशे शस्त्रप्रतापेन करिष्यामो न संशयः। एवमुक्तस्तदा राजा महापार्श्वेन रावणः तस्य सम्पूजयन् वाक्यमिदम् वचनमब्रवीत्। महापार्श्वनिबोधत्वम् रहस्यम् किञ्चिदात्मनः चिरवृत्तम् तदाख्यास्ये यदवाप्तम् पुरा मया। पितामहस्य भवनम् गच्छन्तीम् पुञ्जिकस्थलाम् चञ्चूर्यमाणामद्राक्षमाकाशेऽग्निशिखामिव सा प्रसह्य मया भुक्ता कृता विवसना ततः। स्वयम्भूभवनम् प्राप्ता लोलिता नलिनी यथा तच्च तस्य तथा मन्ये ज्ञातमासीन्महात्मनः। अथ सङ्कुपितो वेधा मामिदम् वाक्यमब्रवीत्। अद्य प्रभृति यामन्याम् बलान्नारीम् गमिष्यसि तदा ते शतधा मूर्धा फलिष्यति न संशयः। इत्यहम् तस्य शापस्य भीतः प्रसभमेव ताम् नारोहये बलात् सीताम् वैदेहीम् शयने शुभे। सागरस्येव मे वेगो मारुतस्येव मे गतिः नैतद्दाशरथिर्वेद ह्यासादयति तेन माम्। को हि सिंहमिवासीनम् सुप्तम् गिरिगुहाशये क्रुद्धम् मृत्युमिवासीनम् प्रबोधयितुमिच्छति। न मत्तो निर्गतान् बाणान् द्विजिह्वान् पन्नगानिव रामः पश्यति सङ्ग्रामे तेन मामभिगच्छति। क्षिप्रम् वज्रसमैर्बाणैः शतधा कार्मुकच्युतैः राममादीपयिष्यामि उल्काभिरिव कुञ्जरम्। तच्चास्य बलमादास्ये बलेन महतावृतः उदितः सविता काले नक्षत्राणाम् प्रभामिव। न वासवेनापि सहस्रचक्षुषा युधास्मि शक्यो वरुणेन वा पुनः। मया त्वयम् बाहुबलेन निर्जिता पुरा पुरी वैश्रवणेन पालिता। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 13 सर्गः।